बुद्धिमान् बालकः। एलापुर्याः अशोकलालस्य पुत्रः माधवः यद्यपि अष्टवर्षीयः तथापि सः महाबुद्धिमान् आसीत्। सर्वे तस्य बुद्धिमत्तां प्रशंसन्ति स्म। सर्वेषु विषयेषु तस्य बुद्धिमत्ता प्रशंसापात्रतां गता आसीत्। किन्तु आश्चर्यं नाम नाणकभेदज्ञाने तदीया बुद्धिमत्ता न प्रसरति स्म। कदाचित् काचित् घटना एवं प्रवृत्ता। अशोकलालस्य बन्धुः श्यामलालः कदाचित् आगतवान्। सः माधवस्य बुद्धिमत्ताविषये बहुधा श्रुतवान् आसीत्। सः माधवस्य बुद्धिमत्तां परीक्षितुम् इच्छन् एकं सुवर्णस्य अपरं ताम्रस्य च नाणकं हस्ते स्थापयित्वा एतयोः यत् रोचते यच्च भवान् अमूल्यं चिन्तयति तत् स्वीकरोतु, तद्भवते एव इति उक्तवान्। माधवः ताम्रस्य नाणकं स्वीकृतवान्। एतत् दृष्ट्वा श्यामलालः हसन् उक्तवान्, सर्वे भवन्तं बुद्धिमन्तं वदन्ति, किन्तु भवान् तु ताम्ररजतनाणकयोः कतरत् श्रेष्ठम् इति एव न जानाति। अहो मूर्खता भवतः इति। अनन्तरदिने ग्रामे सर्वत्र एषा वार्ता प्रसृता। माधवः बुद्धिमान् न, अपि तु मूर्खः। ताम्ररजतनाणकयोः किं मूल्यवत् इति सः न जानाति इति ते परस्परम् उक्तवन्तः। वस्तुस्थितिं प्रत्यक्षं ज्ञातुं ते माधवस्य पुरतः ताम्ररजतनाणके गृह्णन्ति स्म। माधवः सर्वदापि ताम्रनाणकमेव स्वीकरोति स्म। जनाः तं मूर्खं वदन्तः हसन्ति स्म। पुनः कदाचित् अशोकलालस्य गृहं प्रति रामलालः आगतवान्। रामलालः अशोकलालस्य श्यालः। सः कानिचित् दिनानि तस्मिन् गृहे एव वासं कृतवान्। ग्रामीणानां मुखतः माधवस्य मूर्खता तेन श्रुता। सः अपि माधवस्य पुरतः रजतताम्रनाणके गृहीत्वा अपेक्षितं स्वीकरोतु इति उक्तवान्। माधवः ताम्रनाणकम् एव स्वीकृतवान्। एतत् दृष्ट्वा रामलालः अन्ये इव न उपहसितवान्। सः कुतूहलेन पृष्टवान्, माधव, भवतः बुद्धिमत्तायाः वार्ता मया बहुधा श्रुता, किन्तु भवान् तु ताम्रनाणकम् एव सर्वत्र स्वीकरोति। बुद्धिमान् भवान् किं ताम्ररजतयोः मूल्यम् अपि न जानाति इति। जानामि एव इति उक्तवान् माधवः। तर्हि ताम्रनाणकम् एव किमर्थं स्वीक्रियते इति पृष्टवान् रामलालः। तदा माधवः हसन् उक्तवान्, माम, यदि अहं रजतनाणकं स्वीकृतवान् स्याम् तर्हि मया एकवारम् एकं रजतनाणकं प्राप्तं स्यात्। पुनः पुनः मम बुद्धिमत्तायाः परीक्षां कोऽपि न अकरिष्यत्। आदौ मया ताम्रनाणकं स्वीकृतं, ततः मम परीक्षार्थं बहवः नाणकद्वयं मत्पुरतः गृहीतवन्तः। अतः इदानीं मया अनेकानि ताम्रनाणकानि सङ्गृहीतानि। तेषां मूल्यम् अनेकरजतनाणकमूल्यात् अपि अधिकम्। इदानीं भवान् एव वदतु, अहं मूर्खः उत बुद्धिमान् इति। माधवस्य बुद्धिमत्तां ज्ञात्वा नितरां सन्तुष्टः रामलालः शिरश्चालनपूर्वकं तृप्तिं प्रकटितवान्। कथा समाप्ता।